हेतुः आनन्दः कर्तमैश्चैवच्चे क्लेद इति विस्तृतः रुचयस्ते त्रयः पुत्राः स्वयं श्रीदेवी देवतः पद्मासने पद्मभूरो पद्माक्षि पद्मसंवदे स्वाहां मां भजस्वदपद्माक्षीं मे यस्सौख्यं लभाम्यहम् अश्वधायी च गोदायी धनधायी महाधने धनं मे जुषतां देवीं सर्वकामार्थसिद्धये पुत्रपौत्र धनधान्यं हस्ताश्वगोदारदहं प्रजानां भवसे मातः आयुष्मन्दं करोतु मां चन्द्रभां लक्ष्मीं बीजानः सूर्यावां प्रियमेश्वरीं चन्द्राः सूर्याग्निं वर्णाभां महालक्ष्मीः उपास्महे धनमग्निर्धनं भाजुर्धनं सूर्योधनं वसुः धनमिन्द्र बृहस्पतिर्वरुणं धनमस्तुतये वैनतेये सोमं विपतुः वृत्राहां सोमं धनस्य सोमिनो मह्यं ददातु सोमिनो नक्तोदनचमात्पर्य भवन्ति कृतपुण्यानां भक्तानां ते सूक्तं जपेत्सुतः वर्षस्थं ये विभावरिधिवोः अभ्रस्य विद्युतः रहस्तः सर्वबीजान्यहं ब्रह्मणाध्ये शरिदं पद्मनेः पद्मिनीं पद्महस्ते पद्मलतया यथाक्ष्ये पद्मधराय यथाक्ष्ये पद्मिनी पद्महस्ते पद्मालये